सदा परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दं वन्दे महापुरुषते चरणारविन्दम्। वेदस्तुतेः षोडशः यः श्लोकः। तस्य पूर्वार्धस्य विषये गतदिने किमपि प्रतिपादितम्। पूर्वार्धे भगवतः कथायाः माहात्म्यं निरूपितं वर्तते। तत्रोक्तं यत् कथासेवनमात्रतः कथाश्रवणमात्रतः प्राणिनः विधूतपापाः भवन्ति। पापानां फलं वर्तते दुःखं। तो दुःखात् ते मुक्ताः भवन्ति। अनेन दुःख मोक्षेण प्रतिपादितं यत् तेषां दुःख कारणं यत् वर्तते पापं तदेव नष्टं भवति। पापस्येव हि फलं दुःखम्। अतः पूर्वार्ध विषये श्रीधर स्वामिना लिख्यते त्वदीय कथा मात्रेण यदा पापत्यागः। उत्तरार्धः यः वर्तते तस्य वाक्यार्थं प्रतिपादयितुं पूर्वम् एतत् कथनम् आवश्यकं वर्तते। यदि तव कथा मात्रेण पापस्य त्यागः, पापफलस्य दुःखस्य त्यागः भवति तदा एतावान् अंशः अत्र स्वयं योजनीयः। तदा उत्तरार्धस्य वाक्यस्य निराकांक्षता भवति। अतः उत्तरार्धे द्रष्टव्यं क्रियापदं किं वर्तते। अत्र क्रियापदं वर्तते भजन्ति, सेवन्ते। के सेवन्ते? तो ये सेवन्ते, ये पुरुषाः, ये महाभाग्यशालिनः सेवन्ते।
ये सेवन्ते ते कीदृशाः सन्ति, तेषां विशेषणं वर्तते स्वधाम विधुताशय कालगुणाः। अत्र समास विग्रहः एवं कर्तव्यः स्वं धाम स्वधाम। स्वधाम पदस्य अर्थः स्वरूपम् इति टीकायां कृतम्। तस्वधाम्ना स्वरूपेण विधुताः विधुताः कंपिताः विनाशिताः विध्वस्ताः इति विधुत शब्दस्य तात्पर्यार्थः। स्वरूपेण विधुताः, स्वरूपेण नाशिताः। अत्र विधूननं विनाशनं यत् वर्तते क्रियापदं, क्रियातत्वं क्रियानामकं वस्तु यत् वर्तते तं प्रति स्वधाम हेतु भवति, करणं भवति। तो स्वधाम्ना विधुताः विनाशिताः विध्वस्ताः विध्वंसिताः वा इति स्वधाम विधुताः। अग्रे अस्ति आशय कालगुणाः। अत्र आशय शब्दस्य अर्थः स्वामिना अंतःकरणं कृतम्। आशयः अंतःकरणम्। यद्यपि योग शास्त्रे आशय शब्दस्य अर्थः वासना वर्तते, किंतु अत्र आशय शब्दस्य अंतःकरणम् अंतरिंद्रियं मनः चित्तं वा इत्यर्थः स्वीकर्तुं शक्यः। आशमन्तात् शेरते अस्मिन् इति आशयः। यस्मिन् शयनं कुर्वन्ति सूक्ष्मरूपेण विद्यमानाः भवन्ति अनेक जन्मानुष्ठित पुण्य पाप कर्म जन्याः वासनाः संस्काराः यस्मिन् सूक्ष्म रूपेण तिष्ठन्ति सः आशयः। तर्हि आशय पदार्थः अत्र अंतःकरणम्। अंतःकरणे
सूक्ष्मरूपेण अनेकाः वासनाः जन्मजन्मान्तरीयाः वासनाः शेरते सुप्ताः शयिताः भवन्ति। अतः आशयः अंतःकरणम्। अग्रे वर्तते कालः। कालः प्रसिद्धः न्यायवैशेषिक मते कालः द्रव्य विशेषः। आशयश्च कालश्च आशय कालौ इति द्वंद्व समासः कर्तव्यः। तदनन्तरं आशय कालयोः गुणाः षष्ठी तत्पुरुषः समासः त आशय काल गुणाः। द्वंद्व समासस्य अन्ते गुणाः इति पदं प्रयुक्तम्। अतः गुणाः इति पदस्य प्रत्येकम् अन्वयः द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमानं पदं प्रत्येकम् अभिसंबध्यते। यथा वयं यदि ब्रूमः माता पितृचरणौ वंदे, तो माता पिता अत्र द्वंद्व समासः, तर्हि चरणौ इति पदस्य प्रत्येकं योगः मातुः चरणौ वंदे पितुश्च चरणौ वंदे। तथैव अत्र गुणशब्दस्य प्रत्येकं योगः आशय शब्देनापि काल शब्देनापि। तर्हि अर्थः भवति आशयस्य गुणाः, ये आशय गुणाः सन्ति। अंतःकरणस्य ये धर्माः सन्ति। अंतःकरणस्य धर्माः अत्र रागादयः गृह्यन्ते। रागद्वेषादयः धर्माः आशय गुणाः इति शब्देन अत्र प्रतिपाद्यन्ते। पुनः काल शब्देनापि गुणाः इति पदस्य योजनम्। अतः काल गुणाः, तो कालस्य गुणाः सन्ति। कालवशादेव जरा यौवनम, जरा वार्धकम, वृद्धावस्था जरा उच्यते। तो जरा यौवनम कैशोरम बाल्यम एते एताः अवस्थाः याः शरीरस्य सन्ति ते अत्र
कालकृतत्वेन कालजन्यत्वेन कालस्य गुणाः इति पदेन प्रतिपादिताः। अतएव श्रीधरस्वामिना उच्यते आशयगुणाः अंतःकरणधर्माः रागादयः, कालगुणाः जरादयश्च। कालः न्यायवैशेषिक मते द्रव्यम, कालात्मा क्वचित् परमात्मा एव उच्यते। शैवागमे कालः यः वर्तते स शिवस्य संकुचिता नित्यता शक्तिः कालः, यद्वशात् नित्येपि पदार्थे अनित्यतायाः बुद्धिः भवति। अतः कालशक्तिमेव आश्रित्य प्राणिनां जन्मादयः भवन्ति। भर्तृहरि कारिकायां वाक्यपदीयं भर्तृहरेः यत् वर्तते तत्र उक्तं कालः एव जन्मादि विकाराणां कारणम्। अध्याहित कलां यस्य कालशक्तिम् उपाश्रिताः जन्मादयो विकाराः षट् भावभेदस्य योनयः। निरुक्ते भावानां पदार्थानां षड्विकाराः उक्ताः। वार्ष्यायणी नामकः आचार्यः तन्मते षड्भावविकाराः भवन्ति इति वार्ष्यायणिः। तो षड्विकाराः के सन्ति? तो ते सन्ति जायते जन्म भवति, तदा अस्ति इति व्यवह्रियते। यदा कस्यचित् देवदत्तादेः पुत्रः जायते तदा तत्र सत्ता निर्धार्यते अस्ति। तो जायते जन्म, अस्ति सत्ता तत्र भवति। ततः विपरिणमते, तत्र विपरिणामः भवति। ततः वर्धते, यत् शरीरं भवति तत्र वृद्धिः भवति। वृद्धेः अपि काचन सीमा भवति। तदनन्तरम् अपक्षयः भवति, तो अपक्षीयते। अन्ते च विनश्यति, अदर्शनं गच्छति। एवं जन्म, सत्ता, विपरिणामः, अपक्ष वृद्धिः, अपक्षयः, विनाशश्च षट् एते भावविकाराः पदार्थविकाराः उक्ताः। अतः एते कालकृताः भवन्ति। अतः कालगुणाः इति शब्देन अत्र प्रतिपादिताः। तर्हि अर्थः भवति
ये परम सौभाग्यशालिनः परम भाग्यवन्तः अंतःकरणस्य धर्मान् रागादीन् एवं च कालगुणान् शरीरगतान् जरादीन् स्वरूपेणैव स्वधाम्ना स्वस्वरूप ज्ञानेनैव एतान् अंतःकरण धर्मान् कालगुणान् च विधूतवन्तः तिरस्कृतवन्तः अपसारितवन्तः विनाशितवन्तः ते अत्र उच्यन्ते स्वधाम विधुताशय कालगुणाः। स्वेन धाम्ना स्वेन स्वरूपेण स्वकीयं स्वरूपं किं भवति? स्वरूपं चैतन्यं चित् परमात्मा एव वस्तुतः स्वरूपं विराजते। जीवानां स्वरूप लाभः परमात्मा लाभः। जीवो ब्रह्मैव नापरः वस्तुतः इति वेदांत शास्त्रस्य सिद्धान्तः। श्रीमद्भागवतम् अपि समाधिभाषा इति गद्यते। एतदपि वेदान्तमेव। अतः स्वरूपलाभेन स्वरूपेण स्वधाम्ना यैः रागादयः नाशिताः जरा मरणादयः कालकृताः अवस्थाः विनाशिताः ये स्वरूपं प्राप्तवन्तः आत्मानं परिचितवन्तः आत्मानं ज्ञातवन्तः ते एव अत्र स्वधाम विधुताशय कालगुणाः इति शब्देन व्यपदिश्यन्ते प्रतिपाद्यन्ते। तो विधुताशय स्वधाम विधुताशय कालगुणाः ये महान्तः भजन्ति। किं भजन्ति? तर्हि पदं भजन्ति। ये पदं सेवन्ते। पद शब्दस्य अत्र अर्थः स्वरूपम्। ये स्वरूपम् एव आत्मस्वरूपम् एव भजन्ति सेवन्ते। पद शब्देन अत्र स्वरूपम् अभिहितम्। पदगतौ धातुः वर्तते। अतः ये गत्यर्था धातवः ते ज्ञानार्था अपि भवन्ति। अतः पद्यते इति पदम् यत् ज्ञायते यत् आवरणध्वंसेन पूर्वसिद्ध एव यत् प्राप्तमिव भवति। वस्तुतस्तु तत् प्राप्तमेव अस्ति, किन्तु प्राप्तम् इति यथा व्यवह्रियते, यथा कस्यचित् कंठे एव मणिः तिष्ठति सर्वत्र अन्विष्यति मम मणिः कुत्र गतः।
तो पुनः यदा हस्तेन स्पृशति तदा स वदति मणिः मया लब्धः। मणिस्तु तत्र आसीदेव, तस्य विस्मरणं जातम्, अतः विस्मृति कारणात् अज्ञानावरण कारणात् मध्ये अप्रतीयमानः स मणिः उच्यते मया लब्धः। तथैव यत् पद्यते प्राप्यते अथवा गम्यते तत् पदम पदम स्वरूपम, पद शब्दस्य स्वरूपम इत्यर्थः कृतः। तस्वधाम विधुताशय कालगुणाः ये सौभाग्यशालिनः पदम भजन्ति स्वरूपम एव स्वीकुर्वन्ति। देहधर्मान् त्यक्त्वा देहाभिमानं त्यक्त्वा अंतःकरणजे धर्माः सन्ति रागाद्वयः तान् त्यक्त्वा विशुद्धेन अंतःकरणेन स्वरूपम ये विन्दन्ति अस्मृतमणिवत्। तो स्वरूपम ये सेवन्ते, किम सेवन्ते? तो पदम स्वरूपम सेवन्ते। स्वरूपम कीदृशं वर्तते? तेषां सौभाग्यशालिनां स्वरूपं किं भवति? तेषां विज्ञानिनां ज्ञाननिष्ठानां स्वरूपं कीदृशं भवति? तो कीदृशं पदम्? अजस्र सुखानुभवम्। अजस्र सुखम यत् वर्तते, नित्य सुखम यत् वर्तते, तस्य अनुभवः एव स्वरूपम वर्तते, स्वरूप लाभः वर्तते, स्वरूप भजनम वर्तते। यतः जीवः परमार्थतया ब्रह्मणा अभेदेन सस्वरूपं परामृशति। अजस्र सुखानुभवम् इति पदस्य विशेषणम्। अजस्र सुखानुभवम् इति शब्दस्य अर्थः कृतः अखंडानंदानुभवम्। अजस्र शब्दस्य विवरणं वर्तते अखंडः, सुख शब्दस्य विवरणं वर्तते आनंदः। अनुभव पदम तथैव साक्षात्कारम्। साक्षात्कारः एव अखंडानंदानंदस्य अनुभवः। साक्षात्कारः एव स्वरूपं वर्तते। तं स्वरूपं तत्स्वरूपं ये सेवन्ते, ये जुषन्ति, ते तथा भूताः ये सन्ति, तेषां विषये किमुत पुनः वक्तव्यम्? तेषां विषये किं वक्तव्यम्? यत् ते तपांसि जहति, यत् ते दुःखानि त्यजन्ति। तेषां विषये वक्तव्यम् एव नास्ति यत् ते दुःखानि त्यजन्ति। तेषां तु स्वप्नेपि न दुःखम, यतः ते अखंडानंदानुभव स्वरूपे निष्ठाः ते सर्वे
विराजन्ते। ये कथा श्रवणं कुर्वन्ति तेपि पापं तरन्ति, तेपि दुःखानि त्यजन्ति, दुःखानि जहुः। अतः ये एतादृशाः ज्ञानिनः सन्ति, स्वधाम विधुताशय कालगुणाः ये विराजन्ते, ते तपांसि जहुः इति किमु वक्तव्यम्, अर्थात तद विषये किमपि वक्तव्यं नास्ति। तेषां तेपि दुःखं जहति इति वक्तव्यं नास्ति कैमुत्य न्यायेन। कैमुत्य न्यायः एकः भवति, एवं च दण्डापूपिका न्यायः अपि भवति। तत्र एवं भवति, कश्चित् पुरुषः दण्डे अपूपं बद्ध्वा स्वमित्राय दत्तवान् कि हे मित्र, इदं दण्डे बद्धं अपूपं त्वं रक्ष, अहं पुनरागत्य स्वीकरिष्यामि, ग्रहीष्यामि। यदा स पुरुषः गतः पुनः आगतः मित्रं याचितवान्, देहि मे दण्डापूपम्। तदा मित्रेण उक्तम्, अपूपः मूषिकेन भक्षितः, अपूपस्य भक्षणं जातम्। खाद्यं यत् खाद्य पदार्थः अपूप नामा यः दण्डे बद्धः स भक्षितः। एतावदेव तेन एतत् न उक्तम्, अपितु तेन मित्रेण उक्तं दण्डः मूषिकेन भक्षितः। तद्दण्डभक्षणं तेन मित्रेण उक्तं, तर्हि स पुरुषः दण्डभक्षण ज्ञानादेव स्वयं जानाति यत् किम वक्तव्यं यत् अपूपभक्षणे। यदि मूषिकेन दण्डः एव सम्पूर्णः भक्षितः, तर्हि अपूपभक्षणम् अकथितम् अपि ज्ञायते। तथैव अत्र उक्तं ये सूरयः तव अखिल लोकमल प्रक्षालन क्षमं कथा मृत सिंधुम अवगाहन्ते, ते यदि दुःखानि त्यक्तवन्तः तपांसि जहुः, अतः तेषां विषये किं वक्तव्यम्, अकथितम् अपि एतत् प्रतीयते यत् ये एतादृशः ज्ञाननिष्ठाः सन्ति, स्वधाम विधुताखिल कालगुणाः, ये अजस्र सुखानुभवं पदं भजन्ते। पुनः तेषां विषये किमुत वक्तव्यम्, किं वक्तव्यं न किमपि वक्तव्यम्, अकथितम् अपि एतत् प्रतीयते यथा मूषिक कर्तृक दण्डभक्षण ज्ञानेन दण्डबद्धापूपस्य भक्षणं स्वयमेव ज्ञायते। एते ज्ञाननिष्ठाः आनंदानुभव स्वरूप नित्यानंदानुभव भवं स्वरूपं निरंतरं सेवन्ते।
येषां परम सौभाग्यशालिनां स्वरूपं तदेव भवति। अज्ञानिनां तु स्वरूपं देहः भवति। अहं देहः अस्मि, अहं गौरः अस्मि, श्यामः अस्मि, धनिकः अस्मि, दरिद्रः अस्मि, स्त्री अस्मि, पुरुषः अस्मि इति तेषां तथाविधं शरीरं स्वरूपं भवति और तदेव स्वरूपं ते बिभ्रति और तस्य शरीर रूपस्य स्वरूपस्य भरणाय न जाने किं किं कुर्वन्ति। किन्तु एते ये सन्ति तेषाम् अखण्डा नन्दानुभवः यः वर्तते तदेव स्वरूपं भवति। अत्र संबुद्धि पदं वर्तते परम। हे परम, परा समुत्कृष्टा सर्वोत्कृष्टा वर्तते मां शोभा सौंदर्यं यस्य सः परमः। कि हे परम, हे सर्वोत्कृष्ट, हे सर्वाधिक सुंदर, हे सत्य, हे मंगलमय, ये एतादृशाः जनाः एतत् पदं सेवन्ते तेषां विषये किमपि न वक्तव्यम्। एवं वेदस्तुतेः अध्यायस्य 16 श्लोकः। वेदस्तुतिः यतः आरभते ततश्च तृतीयः श्लोकः वर्तते। अतः अस्य अर्थः यथामति अत्र प्रतिपादितः। इति तव सूरयस्त्यधिपतेऽखिललोकमलक्षपणकथामृताब्धिमवगाह्य तपांसि जहुः। किमुत पुनः स्वधाम विधुताशयकालगुणाः परम भजन्ति ये पदमजस्र सुखानुभवम्। ओम शांति शांति शांति।